ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीश्चिक्षुरकोपात् ययौ योद्धमथाम्बिकां सदेवीं शरवर्षेण ववर्षसमरेशुरः यथा मेदगिरे शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव सरोत्करान् जगानतु नगान् बाणैः यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चातिसमुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वा नमासुगैः सछिन्नधन्वा विरथो अताश्वो अतसारथिः अभ्यदावततां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णघारेण मूर्धनि आजगामभुजे सव्ये देवीम् अप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पपाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेपददस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बबिमाम्भरात् दृष्ट्वा तदा पदच्छूलं देवी शूलममुञ्चत तेन तच्छददानीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगामगजारूढः चामरस्त्रुदशार्धनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिकाधृतं हुंकाराभिहतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साच्छिनत् तदसिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिददारिणा युध्यमानौ तदस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति सम्रब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण चिरः चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुट्टिस्थलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैः चूर्णयामास चोद्धतं भाष्कलं बिन्दिपालेन बाणैस्ताम्रं तदान्धकम् उग्रास्यमुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासि नाकायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्ये यमक्षयम् एवं संक्षीयमाने तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याञ्च विदारितान् वेगेन काञ्चिदपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकं
अभ्यधावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः पुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चाम् चिक्षेपचननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेनाहदश्चाब्धिः प्लावयामास सर्वतः दुदसिंहविभिन्नाश्च खण्डं खण्डं युयुर्धनाः श्वासानिलास्ताशतशो निपेतुर्नभसोचलाः इति क्रोधतमाद्मातम् आपतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वैपाशं तं बबन्धमहासुरं तत्याजमागिषं रूपं सोऽपि बद्धो महामृधे तदसिंहो भवत्सद्यो यावत् तस्याम्बिका शिरः चिनत्ति तावपुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषं देवी चिच्छेदसायकैः तं खड्गशर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तं च कर्षजघर्ष च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो मागिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः कृत्वा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जघासा अरुणलोचना ननर्दचासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिमूधरान् सा च तान् प्रकितांस्तेन चूर्णयन्ती सरोत्करैः उवाच तं मदोधूत मुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज चणं मूढ मधु यावत् पिबाम्यहं मया त्वय्यतैत्रैव गर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् तदत्सोऽपि पदाक्रान्तः तया निजमुखात्तदा अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननास तत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुस्तां सुरादेवीं सकदिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतश्चाप्सरो गणाः महादेव्यै नमः।